व्याकरणाक्षरसमाम्नायमधिगम्य महेश्वरात् व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागिरपुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं विघ्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहम्। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरो मम पाहि गुरो। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदाय प्रवर्तकेभ्यः नमो मुनिभ्यः नमो गुरुभ्यः। श्रूयते वा? सुजाता भगिनी श्रूयते वा? श्रूयते वा? श्रूयते वा? अस्तु। सुब्रह्मण्य महोदय श्रूयते वा? श्रूयते। अस्तु। वयम् ईकारान्त पुल्लिंग शब्दानां प्रक्रिया विषये किञ्चित् अध्ययनं कृतवन्तः। तत्र अस्माभिः किं कृतम् इत्युक्ते ईकारान्त पुल्लिंग शब्द विषये आदौ पातिलोकम् इति पपीः सूर्यः इत्यत्र दीर्घाद्धसि च इति तत्र सर्वत्र यण् दीर्घाद्धसि च इति निषेधः, पूर्वसवर्णस्य निषेधः, ततः यण् एवं सर्वत्र यण्णेव भवति पपीः इत्यत्र। अनन्तरं बहुश्रेयसी इति शब्दं वयम् अधीतवन्तः। तत्र बहुश्रेयस् तत्रैव अस्माभिः यूस्त्राख्यो नदी इति नदी संज्ञा विषये प्रथमलिङ्गग्रहणं च, यद्यपि नित्यस्त्रीलिङ्गशब्दः श्रेयसी इति शब्दः, तथापि बहुश्रेयसी इत्यत्रापि नदी संज्ञा अस्ति। प्रथमलिङ्गग्रहणं च इति वार्तिकेन नदी संज्ञा बहुश्रेयसी इत्यस्यापि भवति। तदनन्तरं बहुश्रेयसी शब्दस्य प्रक्रिया विषये आण्नद्याः आटश्च इति नदी संज्ञक विशेषकार्याणि अधीत्य सप्तमी विभक्तौ ङेरां नद्यां नीभ्यः इति तदपि अधीतवन्तः। तदनन्तरं अतिलक्ष्मी शब्दः, अतिलक्ष्मीः अतिलक्ष्म्यौ अतिलक्ष्म्यः इति तस्य विषये किञ्चित् ज्ञातवन्तः। अनन्तरं प्रध्यायति इति प्रधीः, ह्यस्तनकक्षायां प्रध्यायति इति प्रधीः। अत्र प्र उपसर्गपूर्वक ध्यै चिन्तायाम् इति धातोः ध्यायते सम्प्रसारणं च इति वार्तिकेन क्विप् प्रत्यये कृते सम्प्रसारणं भवति। ततः प्रधीति शब्दस्य निष्पन्नं भवति। तस्य प्रातिपदिके सति प्रधीः प्रथ्यौ प्रद्यः इति रूपं भवति। तत्र अस्माभिः अधीतं
प्रध्यायति इति प्रदीहि इति कृते तत्र आदौ पूर्वसवर्णदीर्घे प्राप्ते दीर्घार्धस्य च इति निषेधे सति पुनः इको एणचि इति यण् प्राप्ते तदा अचिष्टु धातु ब्रुवाङ् योर् इयङ् वङौ इति सूत्रेण इयङ् प्राप्तिः अस्ति। तदनन्तरम् अस्य अपवादत्वेन यरनेकाचो असंयोगपूर्वस्य अत्र प्रधी इत्यस्य धी इत्यस्य धी इवर्णान्त धातुः अस्ति। जै चिन्तायाम् इति उक्तम् अस्माभिः। इवर्णान्त धातुः अस्ति। ततः पूर्वं संयोगः नास्ति, इकारात् पूर्वं संयोगः नास्ति। अतः अत्र यरनेकाचो संयोगपूर्वस्य इति यण् भवति, सर्वत्र यण् भवति। प्रधीः प्रध्यौ प्रध्यः प्रध्यं प्रध्यौ प्रध्यः। तत्र तस्मात् च सोनपुंसि इति न भवति, यतोहि पूर्वसवर्णदीर्घः एव निषेधः भवति। कथं तत्र तस्मात् च सोनपुंसि इति प्रश्नः भवति। एवं प्रकृष्टाधीः यस्य सः इति प्रधी शब्दस्य निष्पत्तिः यदा क्रियते तत्र किं भवति, तत्र जै अत्र प्रथमलिङ्गग्रहणं च इति नदीसंज्ञः भवति। अतः आण्नद्याः आटश्च ञेरां नद्यां नीभ्यः इति नदीकार्याणि यानि सन्ति ते अपि भवन्ति इति ह्यः अस्माभिः एतावत् पर्यन्तम् अधीतम्। इदानीम् अद्य अनेकाच् यरनेकाचो असंयोगपूर्वस्य इति अस्ति। तत्र अस्माभिः किम् उच्यते, एवं ग्रामणीः ग्रामं नयति इति ग्रामणीः ङौ तु ग्रामण्याम्। ङौ इत्युक्ते ङि प्रत्यये परे ग्रामण्याम् इति भवति। इदानीं ग्रामणी शब्दस्य रूपाणि यः कोऽपि वदति वा? महादेवन महोदय, तस्य म्यूट् एव न, म्यूट् अटेंडी इज म्यूटेड बाय एन ऑर्गनाइजर। किमर्थम् अनम्यूट् न भवति इति न जानामि। सुजाता भगिनी, ग्रामणी शब्दः ग्रामणी शब्दः कथं भवति? किम् अभवत्? पद्मा मम्मी, ग्रामणी शब्दः अत्र ग्रामणी शब्दस्य ग्रामं नयति इति ग्रामणीः। नी प्रीणने प्रापणे धातोः पिप्रत्यये कृते ग्रामणी इति शब्दः।
इदानीं ग्रामणी इत्यत्र नकारस्य नकारः अस्ति। अग्रग्रामाभ्यां नयतेर्णो वाच्यः इति नकारः नत्वं तत् वार्तिकेन भवति। इदानीं ग्रामणी शब्दे नि इति इवर्णान्त धातुः अस्ति। इवर्णात् पूर्वम् असंयोगः नास्ति, अनेकाच् अंगम् अस्ति, अतः अजादि प्रत्यये परे सर्वत्र यरेनेकाचो इति यण् भवति। अचिष्णु धातु ब्रुवाङ् इत्यस्य इति सूत्रस्य प्राप्तिः एव नास्ति। ग्रामणी शब्दः नित्यस्त्रीलिङ्गः नास्ति, किन्तु साधारण सर्वत्र साधारण त्रिषुलिङ्गेषु समानरूपः अस्ति। ग्रामं नयति इति ग्रामणीः इत्युक्ते समान रूपमस्ति। यूस्त्राख्यो नदी इति नदी संज्ञा न भवति, अतः आट् नुट् नदी कार्याणि न भवन्ति। इदानीं वक्तुं शक्यते ग्रामणीः किं भवति इति। सर्वत्र यण्येव भवति। ग्रामणीः, ग्रामण्यौ, ग्रामण्यः। हे ग्रामणीः, हे ग्रामण्यौ, हे ग्रामण्यः। ग्रामणीं, ग्रामण्यौ, ग्रामण्यः, ग्रामण्यं, ग्रामण्य, ग्रामण्या, ग्रामणीं, ग्रामण्यौ, ग्रामणीं न भवति। यरनेकाच् इति यण् भवति किल। ग्रामण्यं, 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 ग्रामण्यौ, ग्रामण्यः, ग्रामण्यः, ग्रामण्या, ग्रामणीभ्यां, ग्रामणीभिः, ग्रामण्ये, ग्रामणीभ्यां, ग्रामणीभ्यः, ग्रामण्यः, ग्रामणीभ्यां, ग्रामणीभ्यः, ग्रामण्यः, ग्रामण्योः, ग्रामण्यां, ग्रामणीय, ग्रामण्यां किं भवति। ङेरां न वस्तुतः ग्रामण्य प्रधी शब्दे प्रध्यायति इति प्रतीः इत्यत्र प्रद्धि इति भवति, परन्तु अत्र किम् इत्युक्ते ग्रामणी अत्र ङेरां नद्यां नीभ्यः इति नी इति साक्षात् निर्देशः अस्ति। ङेरां नद्यां नीभ्यः, नीभ्यः इति नी इति साक्षात् निर्देशः अस्ति, अतः आम् भवति। तर्हि ग्रामण्याम् इत्येव भवति। ग्रामण्यां, ग्रामण्योः, ग्रामणीषु, ग्रामणीषु। महादेवन महोदय किमपि सन्देहः अस्ति वा? नास्ति जी। एवं ग्रामणी शब्दः। इदानीं प्रश्नः दलकृत्यं यरनेकाचो संयोगपूर्वस्य इत्यत्र अनेकाच् इति किमर्थम् अत्र उक्तम्? यदि अनेकाच् इति न उच्यते तदा किं भवति? अनेकाचः इति किम् इत्युक्ते नीहि नियौ नियः। अत्र किं भवति? अत्र नी शब्दस्य नयति इति नीहि इति शब्दस्य यण्य स्यात्, तदेव अतः अनेकाच् इति उक्तं। नो चेत् नयति इति नीहि इत्यत्र यण् भवति। नीहि नियौ नियः इत्यत्र अनेकाच्त्व अभावात् अत्र अचिष्णु धातु ब्रुवाम् इयङ् वङौ इति इयङ् आदेशः एव भवति। इदानीं नीहि शब्दस्य रूपाणि वदन्तु महादेवन महोदय। अस्तु जी। नीहि, नियौ, नियः, इयङ् आदेशः अस्ति किल। नियौ नियः, नियं नियौ नियः। अस्तु। निया नीभ्यां नीभिः। अस्तु। निये नीभ्यां नीभ्यः, नियः नीभ्यां नीभ्यः, नियः नियोः नियां। सप्तमी विभक्ति नियां नियोः नीषु अस्ति न? नीषु संबोधन प्रथमा विभक्ति। हे नी, हे नियो,
हेनीः हेनियौ हेनियः। समीचीनम्। इदानीं प्रश्नः। नीः इत्यत्र किमर्थं सुलोपः न? सुब्रह्मण्य महोदय। अहं वक्तुं न शक्नोमि। अस्तु। शारदा भगिनी। इदानीं महादेवन महोदयः शब्दम् उक्तवान् नीः नियौ नियः इति। नीः इत्यत्र किमर्थं सुलोपः नास्ति? हल्न्यादि सुलोपः, हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सुलोपः किमर्थं नास्ति? पद्मा भगिनी। तत्र नीः इत्यत्र ण्यन्तत्वं नास्ति। इदानीं सुलोपः हल् हल्न्याभ्यो दीर्घात् हल्न्याभ्यो नी आभ्यो अत्र ण्यन्तत्वं नास्ति। स्त्री प्रत्यय ण्यन्तत्वं नास्ति, अतः अत्र सुलोपः न भवति। इदानीम् अमि नियम् इति अम् अस्ति। नियम् इत्यत्र अमिपूर्वः प्रथमयोः पूर्वसवर्णः अचिष्टु धातु ब्रुवाम् इति सूत्रं कुत्र अस्ति? अचिष्टु धातु ब्रुवाम् इति सूत्रं परसूत्रमस्ति, अतः एतत् सूत्रं सर्वान् बाधित्वा आगच्छति। अत्र नदीसंज्ञा अस्ति वा नास्ति वा? नदीसंज्ञा अपि नास्ति, यतोहि अत्र नित्यस्त्रीलिङ्गशब्दः इयम् एव आदेशः भवति। एवम् अम्बार्तनद्योर्ह्रस्वः इति ह्रस्वः अपि न भवति, हेनीः इत्येव भवति, यतोहि नदीसंज्ञा एव नास्ति। इदानीम् अग्रिमवाक्यम् असंयोगपूर्वस्य इति किम् इति द्वितीयदलकृत्यम्। असंयोगपूर्वस्य इति किम्? महोदय दलकृत्यं नाम किम्? दलकृत्यं नाम इदानीं नीः शब्दः एवमस्ति। दलकृत्यम् इत्युक्ते कीपिंग वन थिंग कांस्टेंट। इदानीं दलकृत्यं नाम प्रश्नः क्रियते यरनेकाच् इत्यत्र अनेकाचः इति किम्? इदानीं पाणिनिः सूत्ररचनां कृतवान्। तत्र अस्माभिः प्रश्नः क्रियते यदि अस्मिन् सूत्रे अनेकाच् इति पदं नास्ति, अन्यत् सर्वम् अस्ति, तदा कुत्र दोषः स्यात् इति प्रश्नः। इत्युक्ते सर्वेषां पदानां सार्थक्यं दलकृत्येन साध्यते। दलकृत्येन साध्यते। अनेकाचः इति किम्? Constant. One you remove and say others are there. What will happen? Where the dosha will come? In which case? In which case dosha will come? Dosha will come. That is what is the intention of a dalakritya. So the sarthakya of every word in the shabda is obtained by doing this dalakritya. No word should be anarthak.
यतोहि तत्र आचार्यः ऋषितुल्यः छन्दोवत् सूत्राणि भवन्ति, एकेनापि वर्णेन आनर्थक्यं न भवेत्। एतत् सर्वं व्याकरणशास्त्रस्य उद्देशः। सिंगल letter cannot be waste, cannot be more or cannot be not be superfluous. That is why दलकृत्या सिद्धांत कौमुदी इत्यादि उपरिस्थन ग्रंथेषु दलकृत्यं बहु अस्ति। लघु कौमुद्यां दलकृत्यं प्रायः न भवन्त्येव, परन्तु अत्र अस्ति। अचिष्टु धातु ब्रुवाङ् इयङ् ओङौ यरनेकाचो इति सूत्रे तत्र दत्तमस्ति। प्रायः तत्र सिद्धांत विषये प्रत्युदा लघु कौमुदी सिद्धांत कौमुद्योः भेदः प्रायः वृत्तिषु प्रायः भेदः नास्ति, सूत्राणां न्यूनता अस्ति। दलकृत्यानि एतादि विचाराः तत्र सिद्धांत कौमुद्यां भवन्ति। अत्र प्रायः तत् न्यूनमस्ति। अवगतम्। अस्तु, इदानीम् असंयोगपूर्वस्य इति किम् इति द्वितीयः दलकृत्यम्। असंयोगपूर्वस्य इति किम्? सुश्रियौ यवक्रियौ इत्यत्र यण्ण। सुश्रियौ नाम किम्? सुष्टु श्रयति इति सुश्रीः, सुपूर्वक श्री धातुः, श्री धातोः सेवायाम् इति अर्थः अस्ति। एवं श्री धातोः सुपूर्वक श्री धातोः विप्रत्यये कृते सुश्री इति भवति, तदनन्तरं दीर्घः भवति, सुश्री इति भवति। सुष्टु श्रयति इति इत्युक्ते सर्वलिंगेषु समानं भवति। अतः नदी संज्ञा नास्ति, इत्युक्ते नित्यस्त्रीलिङ्गत्वं नास्ति, नदी संज्ञा नास्ति। नित्यस्त्रीलिङ्गत्वं नास्ति, नदी संज्ञा नास्ति। इदानीम् इकारः अस्ति, सुश्री शब्दः इकारः। इकारात् पूर्वं किम् अस्ति? श रा इति संयोगः अस्ति। यरनेकाचो इति सूत्रे असंयोगपूर्वस्य इति यदि न उच्यते तर्हि सुश्रियौ इत्यत्र किं भवति? यण् भवति। परन्तु इदानीं किं भवति? यण् न भवति। इदानीं यण् न भवति, यण् न भवति। एतदेव प्रयोजनं। सुश्रियौ यवक्रियौ इत्यत्र यण् मा भूत् इति कारणेन पाणिनिः यरनेकाचो इति सूत्रे असंयोगपूर्वस्य इति लिखितवान्, इति सूत्रं कृतवान्, इति सूत्ररचनां कृतवान्। अतः अजादिप्रत्यये परे यण् सुश्रियौ यवक्रियौ इत्यत्र यण् न भवति। यवक्रियौ इत्यस्य अर्थः यवान् क्रीणाति इति यवक्रीः। क्री धातोः विप् प्रत्ययस्य रूपम्। एवं अत्रापि धात्ववयव संयोगपूर्वकत्वात् इत्युक्ते अत्र धात्वय अवयवः एव संयोगः। यदि धात्ववयवः न संयोगः, यदि उपसर्गः वा किमपि अन्यत् अस्ति चेत् तत्र यण् भवति। अत्र धात्ववयवः अस्ति। श्रयति इति श्रीः इति अस्ति। अतः श्र इति धात्वयव अवयवस्य संयोगः। अतः अत्र यण् न भवेत् इति कारणेन असंयोगपूर्वस्य इति उक्तम्। एवं यवक्री शब्दः कथं भवति इत्युक्ते यवक्री शब्दः पुनः असंयोगपूर्वस्य इत्यस्य प्रत्युदाहरणम्
अत्र डुक्री द्रव्यविनिमये इति धातोः क्विप् प्रत्ययः सुश्री शब्दस्य समानमेव भवति। सर्वत्र अजादिप्रत्ययेषु इयङ् भवति। अचिष्टु धातु ब्रुवान् इति इयङ् भवति। नदी संज्ञा नास्ति। इदानीं यवक्री सुश्रीः इति अभवत्। अग्रिमसूत्रं गतिश्च इति अस्ति। इदानीं गतिश्च इति सूत्रं प्रथमाध्यायस्य चतुर्थपादस्य 59 वा 60 वा अस्ति। चतुर्थ 60 वा अस्तु। षष्टितमं वा ऊनपञ्चाशत्तमं सूत्रम्। अस्य अर्थः प्रादयः क्रियायोगे गतिसंज्ञाः स्युः। ततः पूर्वं प्रादयः क्रियायोगे इति अस्ति। उपसर्गात् क्रियायोगे प्रादयः गतिश्च इति सूत्रस्य क्रमः, सूत्राणां क्रमः। प्रादयः क्रियायोगे गतिसंज्ञकाः भवन्ति। इदानीं आकडारादेका संज्ञा इति प्रथमाध्यायस्य चतुर्थपादे प्रथमं सूत्रम्। आकडारादेका संज्ञा कडाराः कर्मधारये इति सूत्रपर्यन्तम्। अष्टाध्यायी अस्ति वा सर्वेषां हस्ते? अस्ति। कृपया अष्टाध्यायीम् उद्घाटयतु। चतुर्थपादे प्रथमसूत्रम् आकडारादेका संज्ञा। कडाराः कर्मधारये इति कुत्र अस्ति पश्यतु। कडाराः कर्मधारये इति सूत्रं कुत्र अस्ति? टू 38 सर। 2 to 38 तावत् पर्यन्तम् एकसंज्ञाधिकारः विद्यते। एकसंज्ञाधिकारः विद्यते इत्युक्ते यदि संज्ञा आगच्छन्ति एकस्य एका एव संज्ञा इति नियमः। इदानीं गतिश्च प्रादयः उपसर्गाक्रियायोगे गतिश्च इति तत्र सूत्रक्रमः अस्ति। प्रादीनाम् इत्युक्ते 21 उपसर्गाणाम् उपसर्गाक्रियायोगे उपसर्गसंज्ञा अस्ति। प्रादीनाम् 21 प्रादयः कति सन्ति? प्रादयः 21 सन्ति। तेषाम् उपसर्गसंज्ञा अस्ति क्रियायोगे। इदानीम् उपसर्गसंज्ञा अस्ति। इदानीं पुनः तेषां गतिसंज्ञा विधीयते। अस्माभिः प्रश्नः पृच्छ्यते कथम् अत्र आकडारादेका संज्ञा इति एका एव संज्ञा अस्ति, कथम् इदानीं संज्ञाद्वयस्य प्रसक्तिः इति प्रश्ने कृते तदा उच्यते गतिश्च इत्यत्र चकारः अस्ति, अतः चकारनिर्देशात् अत्र संज्ञाद्वयं स्वीकर्तुं शक्यते। तदनन्तरं प्राग्रीश्वरान् निपाताः इति सूत्रमस्ति। प्राग्रीश्वरान् निपाताः इति सूत्रं कुत्र अस्ति? कृपया पश्यन्तु। 1455 वा 55 वा 56 वा अस्ति? 56 56तमं। तर्हि प्राग्रीश्वरान् निपाताः इति सूत्र अधिकारसूत्रमस्ति। तत्र पठितत्वात् निपातसंज्ञा अपि अस्ति। यदि निपातसंज्ञा अस्ति तस्य किं प्रयोजनम् इति प्रश्नः। स्वरादिनिपातम् अव्ययम् इति तस्य प्रयोजनम्। निपातानाम् अव्ययसंज्ञा विधीयते, अतः संज्ञा निपातसंज्ञापि
प्राग्लीश्वरान् निपाताः इति एतेषां निपातसंज्ञा अपि अस्ति। इदानीं प्रश्नः अस्ति, यदि प्रादीनाम् उपसर्गसंज्ञा अस्ति तेन क्रियायोगे तर्हि गतिसंज्ञा अपि अस्ति। किमर्थं गतिसंज्ञायाः प्रदानं? गतिसंज्ञायाः प्रदानं why are we giving two sannyas to pradis? There are 21 pradis. In front of kriyas they get the name upasarga. Why are we giving gati another name which is not required? Wherever gati karya is there, you tell it as upasarga. Why are you telling gati and giving one more name and confusing everybody? Iti tatra prashnah. Tada uchyate अत्र गतिसंज्ञक शब्दाः न तु केवलं प्रादयः. Only pradis do not get gati sanya. There are other shabdas also which get gati sanya. Which are those shabdas? Uryadit chvidatascha 1460. कृपया अष्टाध्यायीं पश्यन्तु. इदानीं सूत्रक्रमम् एकवारं पठतु महादेवन महोदय. प्रादयः 58. उपसर्गाः क्रियायोगे 59. गतिश्च 60. Then uryadi chvidatascha is 61. अनुकरणं चानिति परम्. It is अनुकरणं चानिति परं 62. इदानीं उर्यादि चुडातश्च also उर्यादि शब्दाः, च्यवन्त शब्दाः, डाजन्त शब्दाः. डाचश्च इत्युक्ते डाजन्त शब्दाः क्रियायोगे गतिसंज्ञकाः भवन्ति. That is the meaning of uryadi chvidatascha. So that means there are other shabdas which get gati sanya, not only pradayah 21, whereas upasarga is valid for only 21. Avagatam va? Ataha Paninihi had to give gati sanya. Why did he give for these gati sanya? There are other karyas which are going to come later. Anukaranam chaniti param ityukte anukaranam kriyayoge yadi anukaranam asti tarhi gati sanyakaah bhavanti. Yadi इदानीम् अत्र एवम् अस्ति, यदि सर्वत्र गति संज्ञा सर्वत्र उपसर्ग संज्ञा इत्येव पाणिनिना क्रियते तर्हि अन्य गति संज्ञक शब्दानां उर्यादि च्यवन्त डाजन्त शब्दानां का गतिः? तेषां कृते पुनः गतिग्रहणं कर्तव्यमेव. अतः पाणिनिः किं कृतवान्? प्रादीनां क्रियायोगे गतिसंज्ञा भवन्तु, तेषां उपसर्गसंज्ञा भवतु, गतिसंज्ञा अपि भवतु, गतिश्च इति सः उक्तवान्, चकारमपि योजितवान्. अतः एकं consolidated comprehensively he has dealt with the subject. महादेवन महोदय अवगतं वा? अवगतं. सुजाता भगिनी सेल्फ म्यूटेड वा? न, सुजाता भगिन्याः कंप्यूटर मध्ये किञ्चित् क्लेशमस्ति. सा श्रोतुं शक्यते परन्तु सम्भाषणं कर्तुं न शक्यते. एवम् अस्तु. इदानीं गतिसंज्ञका गतिश्च इति गति एतत् संज्ञासूत्रं गतिश्च इति संज्ञासूत्रम् अस्ति. गतिश्च इति इदानीं संज्ञासूत्रं कुतः अस्मिन् प्रकरणे ईकारान्त पुल्लिङ्ग शब्द प्रकरणे किमर्थं दत्तम् इति प्रश्नः. तदा उच्यते, अग्रिमवार्तिकम् आगच्छति, गतिकारकेतर पूर्वपदस्य यण् नेष्यते इति. यदि यत्कोऽपि शब्दः भवति तस्य पूर्वपदं गतिसंज्ञको वा गतिसंज्ञकः कारकभिन्न शब्दः भवति. गतिसंज्ञकः अस्ति चेत् कारकभिन्नं शब्दम् अस्ति चेत् यर् यन् अनेकाचः इति यण् न भवति.
इदानीं यर्यनेकाचः अतिष्ठु धातु ब्रुवाङ् इत्यस्यैव प्रसङ्गः। इदानीं यरनेकाचः इति कुत्र उदाहरणं पश्यामः। शुद्धधियौ इति अस्ति। शुद्धाधीः यस्य सः, धी शब्दः, शुद्धाधीः यस्य सः शुद्धधीः बहुव्रीहि समासः। शुद्ध इति शब्दं पूर्वपदं, धी इति शब्दम् उत्तरपदं। पूर्वपदं न तु गतिसंज्ञकः अस्ति न कारकम् अस्ति। अतः कारकं नाम कर्तृकारकं, कर्मकारकं, करणकारकं, संप्रदान अपादान अधिकरणकारकम्। अत्र कारकमपि नास्ति, गतिसंज्ञकोऽपि नास्ति। शुद्धा इति धी शब्दस्य विशेषणम् अस्ति। अतः अत्र यरनेकाचो असंयोगपूर्वस्य इति सूत्र अनुसारेण अत्र सर्वे नियमाः, सूत्रनियमाः अत्र समभवन्ति। तथापि अत्र यण् न इष्यते। अत्र यण् अस्माभिः न इष्टः। यतोहि अत्र किम् अस्ति, गतिकारक गतिसंज्ञा नास्ति, कारकसंज्ञा नास्ति पूर्वपदस्य। अतः किं भवति, अतिष्ठु धातु ब्रुवाङ् इति यङ् एव भवति, न तु यण् इति केन वार्तिकेन, अनेन वार्तिकेन इति उच्यते। शुद्धादिः शुद्धधी शब्दः नित्य, धी शब्दः नित्यस्त्रीलिङ्गः। अतः प्रथमलिङ्गग्रहणं च इति शुद्धधीः इत्यस्य यूस्त्राख्यो नदी इत्यनेन नदीसंज्ञा तु अस्ति। परन्तु नेयङ् स्थानावस्त्री इति एकं सूत्रम् अस्ति। तस्य नेयङ् न यङ् वङ् स्थानौ अस्त्री। यदि स्थानौ इत्युक्ते, एकनिमिषं, नेयङ् स्थानावस्त्री इति स्त्रीलिङ्गप्रकरणे अस्ति सूत्रम्। कुत्र अस्ति इत्युक्ते, विभाषा समासे बहुप्रियौ। टू 29 मध्ये अस्ति। लघुकौमुद्याम् अजन्त स्त्रीलिंग प्रकरणे नेयङ् वङ् स्थानावस्त्री इति सूत्रमस्ति। यङ् वङौ स्थितिः ययोः तौ ईदूतौ नदीसंज्ञौ न स्तः। यदि ईकार ऊकारस्य स्थाने यङ् वङ् भवति इत्युक्ते स्थानौ भवति, ईकार ऊकारस्य स्थाने यङ् वङ् आदेशः भवति, तत्र नदीसंज्ञा न भवति, स्त्री शब्दं विहाय इति अस्ति। स्थानि अत्र शुद्धधी इत्यस्य स्थानि, शुद्धधी इत्यत्र ईकारस्य स्थानि, इकारस्य स्थाने यङ् आदेशः। एवं स्थानौ आदेशः यदि अस्ति चेत् अत्र निषेधः। एवं शुद्धधी, शुद्धादीः यस्य सः इत्यत्र एवं तत्र नदीसंज्ञापि नास्ति, यरनेकाचिति यण्णपि नास्ति, नदीसंज्ञककार्याणि यण् नास्ति, यङ् एव अस्ति। नदीसंज्ञककार्याणि न भवन्ति, यतोहि नदीसंज्ञा नास्ति।
शुद्धं ध्यायति इति यदि अस्ति, इदानीं विग्रहः अस्ति चेत्, शुद्धं ध्यायति इति अस्ति चेत् किं भवति? शुद्धम् इत्यत्र कर्मकारकम् अस्ति, शुद्धं ध्यायति कर्मकारकम् अस्ति, अतः कारकपूर्वत्वम् अस्ति। कारकपूर्वत्वम् अस्ति चेत् पूर्वपदं कारकम् अस्ति, अतः किं भवति? यण् भवति इत्युक्ते शुद्धधीः, शुद्धध्यौ, शुद्धध्यः इति भवति। अत्र नदी संज्ञा नास्ति, यतोहि शुद्धं ध्यायति इत्यत्र, ध्यायति इत्यत्र कुत्र स्त्रीलिङ्गशब्दः, अतः धी शब्दः नास्ति, अतः नदी संज्ञा नास्ति। नदी संज्ञककार्याणि न भवन्ति, परन्तु कारकमस्ति। कारकमस्ति इति कारणतः अत्र यण् यरनेकाच् यण् भवति। कुत्र? शुद्धं ध्यायति इत्यत्र। शुद्धाधीः यस्य सः इत्यत्र बहुव्रीहि समासः। धीः इति नित्यस्त्रीलिङ्गशब्दः। योस्त्राख्यो नदी इति नदी संज्ञा यद्यपि नदी संज्ञा भवति, नेयङ् स्थानावस्त्री इति अनेन स्थानिवत्वेन नदी संज्ञायाः प्राप्तत्वात् अत्र नदी संज्ञायाः निषेधः। कृपया don't feel that all these ikaranta shabdas are getting confused. Even first time anybody reads ikaranta pullinga shabda, first of all ikaranta pullinga shabdas shabda manjari मध्ये विशेष शब्द मध्ये भवन्ति। अस्माभिः तत्र विशेष अवधानं वयं यदा छात्राः भवामः तदा विशेष शब्दानां पठनमेव न भवति। तदनन्तरम् इदानीं तस्य प्रक्रिया, तस्य यण् नदी संज्ञा किं कारकं गति एतत् सर्वं विहाय बहु कन्फ्यूसिंग अस्ति। अहम् अद्यैव अन्तिम 15 निमेषाः मध्ये तत् समरैस् करोमि। How many types of ikaranta shabdas are there, how they have to be classified, what are the cases possible, कथं तस्य संग्रहः इति एकं संग्रहं कृतवान्। तत् संग्रहं यथामति उपस्थापयामि। अग्रिम शब्दः अस्ति सुष्ठु ध्यायति इति सुधीः। सुष्ठु ध्यायति इति सुधीः। सुधीः इत्यत्र ईकारान्त पुल्लिङ्गशब्दः सुधीः, सुधियौ, सुधियः। तत्र किं भवति? ध्यै चिन्तायाम् इति धातुः अस्ति, ध्यायते सम्प्रसारणं च इति कृत्व तद् परन्तु अत्र गतिकारकेतर पूर्वपदस्य यदि सुष्ठु ध्यायति इति अस्ति किल, अजादिप्रत्ययेषु यरनेकाच असंयोगपूर्वस्य इति यण् भवति। तदा अग्रिमसूत्रं प्रवर्तते नभूसुधियोः। नभूसुधियोः इति अग्रिमसूत्रं, षष्ठाध्यायस्य चतुर्थपादस्य सूत्रम्। इणो यण् इति यण् अनुवृत्तिः, ओ सुपि इत्यत्र सुपि इति अनुवृत्तिः, अचिष्टु धातु इति अचि इति अनुवृत्तिः। एतयोः नाम भूशब्दस्य सुधी शब्दयोः किं भवति? यण् न भवति। अचि परे सुपि परे यण् न भवति। यण् न भवति। केन सूत्रेण यणः प्राप्तिः? केन सूत्रेण यणः प्राप्तिः इत्युक्ते यरनेकाचो इति सूत्रेण यण् प्राप्तिः। नभूसुधियोः इति यण् निषेधः। इदानीं सुष्ठु ध्यायति इति सुधीः। यदि शोभनाधीः यस्य सः सुधीः इति भवति चेत्
दीहि दीहि इति नित्यस्त्रीलिङ्गशब्दः, अतः नदीसंज्ञा प्राप्तिः अस्ति। नदीसंज्ञा प्राप्तिः अस्ति नेयङ् वङ् स्थानावस्थी इति निषेधः। एवं तत्रापि सुधीः सुधियौ सुधियः इत्येव रूपम्। अस्तु। एवं सुधीः सुधीः सुधियौ सुधियः, हे सुधीः हे सुधियौ हे सुधियः, सुधियं सुधियौ सुधियः, सुधिया सुधीभ्यां सुधीभिः, एवं भवति। यन् सर्वत्र अजादि प्रत्ययेषु अचिष्टु धातु पूर्वाम् इति यङ् भवति। नभूसुधियोः इति निषेधः। अग्रिमशब्दः एवमेव सुखम् इच्छति इति सुखीः। सुखीः इत्युक्ते सुखम् इच्छति यः कोऽपि मनुष्यः, स्त्री वा भवतु पुरुषं वा भवतु कुलं वा भवतु, सुखीः सुख्यौ सुख्यः इति भवति। तत्र किं भवति? सुखी सुख्यौ सुख्यः इत्यत्र सुखम् आत्मनः इच्छति। वस्तुतः सुखम् इच्छति इति तत्र न लेखनीयं। सुखम् आत्मनः इच्छति इति सुखीः। सुख आत्मनः क्यच् इति क्यच् प्रत्ययः भवति। सनाद्यन्ता धातवः इत्यनेन समुदायस्य धातुसंज्ञा भूत्वा सुखो धातु प्रातिपदिकयोः एतत् सर्वं भवति। अस्तु, तत्र वस्तुतः सुखम् आत्मनः इच्छति इति सुखीः इति भवति। एवं सुतम् आत्मनः इच्छति इति सुतीः। यः पुत्रकामः अस्ति, यः वा या वा पुत्रकामः कामः अस्ति, सुतीः सुतीः सुत्यौ सुत्यः। एवं तत्र अत्र किं भवति? अत्र कार्यं किम्? अत्र सुख्यं यन् सुखी सुखीः सुख्यौ सुख्यः, अत्र यन् भवति। यरनेकाचो इति यन् यन् भवति। सुतीः सुत्यौ सुत्यः, यरनेकाचो इति यन् भवति। ह्यत्यात् परस्य इति एकं सूत्रं विद्यते। ह्यत्यात् परस्य, ह्यत्यात् परस्य इति सूत्रं किं करोति? उत्वम् उत्वं करोति। इदानीं सुख्युः सुत्युः इति पंचमी विभक्तिः षष्ठी विभक्तौ उकारः भवति किल? तत्र ह्यत्यात् परस्य इति उकारः भवति। एवं ईकारान्त पुल्लिङ्गशब्दानाम् इदानीं संग्रहं कुर्मः। There are about 6 to 7 types of ईकारान्त पुल्लिङ्गशब्दास्. This is the most important part of the entire ईकारान्त पुल्लिङ्गशब्दास् summary. यदि एतत् न भवति, ममापि कश्चन, यद्यपि अहं सिद्धान्तकौमुदी अध्ययनं समापितवान्, तथापि ममापि भ्रमः भवति कदाचित्, कुत्र नदीसंज्ञा कुत्र न नदीसंज्ञा कुत्र किम् इति। एवम् एकवारं किं कृतवान्, एकं टेबल रूपेण संग्रहं कृतवान्। प्रथमविधः ईकारान्त पुल्लिङ्गशब्दः अनदीसंज्ञकः, नदीसंज्ञा न भवति, धातुः अपि न भवति। So the first type of ईकारान्त पुल्लिङ्ग शब्दास् is
where there is no nadi sanya does not come into play at all. No dhatu, it is not at all a dhatu. So यदि धातुः नास्ति तर्हि तस्य औणादिकत्वेन निष्पत्तिः, औणादिक वातप्रमी शब्दः यथा अस्ति तदा किं भवति इत्युक्ते सर्वत्र इको एणचि इति यणादेशः. अस्माकं वातप्रमी शब्दः पपी शब्दः अस्ति किल, पपी शब्दः सर्वत्र किं भवति यणादेशः अमि पूर्वरूपं भवति, शसि पूर्वसवर्णदीर्घः भवति, नौ सवर्णदीर्घः भवति. नौ इत्युक्ते सप्तमी एकवचनम्. एतत् प्रथम फर्स्ट टाइप नंबर 1. द्वितीय विधः किम् अस्ति इत्युक्ते नदी संज्ञकः अस्ति, अधातुः अस्ति, धातुः नास्ति. तदा किं भवति? नदी संज्ञकः इत्युक्ते नदी कार्याणि भवन्ति. नदी कार्याणि नाम आण्नद्याः आटश्च येरां नद्यां निभ्यः न अम्बार्तनद्योर् ह्रस्वः, संबुद्धि ह्रस्वः, नित्सु आडागमः, आमि नुट् ह्रस्वनद्यापो नुट्, नदी संज्ञक नुट्टागमः, ञेः आमादेशः. नदी संज्ञक कार्याणि भवन्ति, परन्तु धातुः नास्ति. अतः अतिष्ठु धातु वा यरनेकाचो इति वा किमपि तत्र प्रसक्तिः नास्ति. इको एणचि इति यणादेशः अमि पूर्वरूपं, शसि पूर्वसवर्णदीर्घः, ङौ सवर्णदीर्घः. उदाहरणं बहुश्रेयसी शब्दः, अतिलक्ष्मी शब्दः. अत्र अतिलक्ष्मी इत्यत्र अज्ञन्तत्वात् न सुलोपः, बहुश्रेयसी इत्यत्र ज्ञन्तत्वात् सुलोपः. आगतं वा? टाइप 2 सम्बुद्धवीर सम्बुद्धं विहाय, करेक्ट. टाइप 2, दिस इज टाइप 2. इदानीं तृतीय विधः अनदी संज्ञकः परन्तु धातुः. सो वी आर गोइंग फर्स्ट टाइप अनदी संज्ञकः अधातुः, then we are keeping nadi sanyakah adhatuh, then we are going to anadi sanyakah and dhatu. यदि अनदी संज्ञकः धातुः तत्रापि क्वेश्चन्स. असंयोगपूर्वकः धातुः, असंयोगपूर्वकः इकारः इत्युक्ते अनेकाच् अङ्गम्. असंयोगपूर्वकः धातुः अनेकाच् अङ्गम्. तदा किं भवति? सर्वत्र अजादिप्रत्ययेषु यरनेकाचो संयोगपूर्वस्य इति यणादेशः. अमी पूर्वरूपं भवति, शसि पूर्वसवर्णदीर्घः भवति, नौ सवर्णदीर्घम्, एतत् नौ सवर्णदीर्घम्, एतत् सर्वं बाधित्वा यरनेकाचः. सर्वत्र बाधः, अमी पूर्वसवर्णदीर्घस्य बाधः, शसि अमी पूर्वरूपस्य बाधः, शसि पूर्वसवर्णदीर्घस्य बाधः, नौ सवर्णदीर्घस्य च बाधः. सर्वत्र यण्येव. प्रध्यायति इति प्रदीः. क्विबन्तवातप्रमी शब्दः, उन्नीः, ञेः आमादेशः विशेषः. ग्रामणीः. सखायम् इच्छति इति सखीः, सुखमिच्छति इति सुखीः, सुतीः, लुनीः, क्षामीः, प्रस्तीमीः. एते शब्दाः नसि नसोः उत्वम्. प्रस्तीमीः इत्यत्र उत्वं भवति क्यत्यात्परस्य इत्यनेन. एवं तृतीयो विधः अनदी संज्ञकः बट धातु. क्लियर? एतस्य अभ्यासः बहु आवश्यकः. प्रथमं शब्दरूपाणाम् अभ्यासः, अनन्तरं प्रक्रियाणाम् अभ्यासः. when you do the prakriya and shabdarupas, then when you come to the summary you will understand the summary. परन्तु मया एवं summary कर्तुं शक्यते इति इदानीं दर्शयामि. एवं अस्माभिः सुलभतया विषयविभागं कृत्वा ज्ञातुं शक्यते, न तु अत्र भ्रमस्य अवकाशः वा न तु भयस्य अवकाशः. महोदय, क्षामीः इति शब्दे, क्षामीः इति शब्दे उत्वं कथं भवति? तत्र सकारः नास्ति, तकारः अपि नास्ति. क्षामीः अत्र
क्षामि इत्यत्र तकार शब्दात् परस्य एकं क्षणम्। क्षामि इत्यत्र अन्यत् सूत्रमस्ति वा? शब्दात् परस्य इत्येव तप् क्षामि तप् प्रत्ययस्य नकारः मकारः भवति। दृष्ट्वा वदामि भो। अनन्तरं चतुर्थो विधः नदीसंज्ञकः धातुः। धातुः अपि अस्ति, नदीसंज्ञकः अस्ति, असंयोगपूर्वक इकारः अस्ति, अनेकाचङ्गम् अस्ति। तर्हि किं भवति? सर्वत्र यरनेकाचो इति यण् भवति। नदीसंज्ञकः अस्ति, नदीसंज्ञककार्याणि भवन्ति। प्रकृष्टादीः यस्य सः प्रदीः कुमारी। कुमारी इति शब्दः अस्ति। एवं ईकार नदीसंज्ञकः धातुः। एवं पञ्चमविधः अनदीसंज्ञकः धातुः। अनदीसंज्ञकः इत्युक्ते संयोगपूर्वक अनदीसंज्ञ धातुः संयोगपूर्वक इकारः अस्ति, एकाच अङ्गमस्ति, गतिकारकेतरपूर्वकः वा सुधीशब्दः वा अस्ति। इत्युक्ते नभू तत्र किम् अस्ति? एका अत्र अचिष्टु धातु यरनेकाच् इत्यस्य प्रसक्तिः एव नास्ति। अचिष्टु धातु इति इयङ् आदेशः एव भवति सर्वं बाधित्वा। नीः सुश्रीः यवक्रीः इत्यत्र एवं भवति। षष्ठो विधः नदीसंज्ञकः धातुः, परन्तु संयोगपूर्वकः इकारः एकाचङ्गं गतिकारक इतरपूर्वकः अस्ति। शुद्धादीः यस्य सः, परमादीः यस्य सः, एतादृशशब्दाः। तदा किं भवति? सर्वत्र अजादिप्रत्ययेषु अचिष्टु धातुब्रुवाङ् इति इयङ् आदेशः। अमि पूर्वरूपं शशि पूर्वसवर्णदीर्घं सर्वं बाधित्वा इयङ् आदेशः भवति। परन्तु नदीसंज्ञकः इति उक्तत्वात् नदीसंज्ञककार्याणि भवन्ति। एवं ईकारान्त पुल्लिङ्गशब्दानां समाप्तिः लघुकौमुद्याम् एवं रीत्या समाप्तिः अस्ति। सिद्धान्तकौमुद्यां तु इतोपि बहवः शब्दाः सन्ति, परन्तु अत्र this requires thorough practice, thorough revision, one time writing and then पुनः recording इत्यादि पुनः तत्र श्रवणेन तत्र एतस्य धारणं भवति। People can see and tell. Without seeing, if you have to tell ईकारान्त पुल्लिङ्ग शब्दास्, very difficult प्रक्रिया। तत्र कुत्र नदीसंज्ञा, कुत्र नदीसंज्ञा नास्ति, कुत्र क्विप्, कुत्र सर्वं बहु भ्रमात्मकम् अस्ति। अभ्यासेन साधयितुं शक्यते। कृपया अस्य अभ्यासम् अद्यैव करोतु इति प्रार्थे। इदानीम् अग्रिम विषयः उकारान्तशब्दाः, पुल्लिङ्गशब्दाः। उकारान्तशम्भुः हरिवत् भवति। तत्तु शम्भुः हरिवत् एवं भान्वादयः इति तत्र उक्तम्। तृज्वत् क्रोष्टुः इति अग्रिमसूत्रं, तदग्रिमकक्षायां पश्यामः। Can we have a class tomorrow? I have a problem. Oh, अस्तु तर्हि
अग्रि क्लेशः नास्ति अग्रिम ट्यूस्डे Next Tuesday also I am wanting 1 day's leave. I have to go to Delhi. I am Yes. receiving an award. ओ किम् अवार्ड Lifetime Achievement Award. ओ फ्रॉम whom from for what purpose This is from Society of Automotive Engineers, USA. Society of Automotive Engineering oh USA I have to go to Delhi for receiving. wow sir for what reason did you get that award sir This is for research work in automotive engineering. oh what did you do sir Was doing work on IC engines for IC. reducing pollution. oh I see it's for addition so which automobile you experimented on All engines, mainly diesel engines. diesel engines okay diesel engines Hmm. so which company you work for sir Amalgamations Group, Simpson and Company. oh amalgamations oh Uh, अस्तु so Tuesday, one day I have to be away. I have to go to Delhi on Tuesday. तर्हि see the new learners for Siddhanta Kaumudi are only you and Sujata Bhagini in this group because Subramanya Mahodaya okay he is a learner Sharada Bhagini also knows Siddhanta Kaumudi little bit so ideal situation would be we would then can you come back on Wednesday no Yes, Wednesday. Yes, Wednesday night I will be available. Wednesday night is okay. तर्हि एकं Wednesday I will be in Chennai, so Wednesday. तो तर्हि एकं कार्यं कुर्मः ट्यूस्डे वयम् उकारान्त पुल्लिङ्ग शब्दानां प्रक्रिया विषये ज्ञानं प्राप्नुमः उकारान्त पुल्लिङ्ग शब्दाः तत्र हरिवत् भवन्ति तदेकं पुनरावर्तनं कृत्वा पुनरावर्तनम् आवश्यकं तस्य विषये यतोहि हरिशब्दः इकारान्तः पूर्वं पाठितम् अतः पुनरावर्तनं कृत्वा त्रिज्वत्क्रोष्टुः इति अग्रिमसूत्रं अग्रिमकक्षायां कुर्मः अस्तु, धन्यवादः. अस्तु धन्यवादः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारम्